अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते अस्मद्गुरुपरम्परायै नमो नमः। भक्तियोगः पूर्वशेषोऽन्तिमो श्रीमान् वेङ्कटनाथार्यः कवितार्किकेसरी वेदान्ताचार्यवर्यो मे यदि परिवृढो यद्गीतानामदर्शयन् अदर्शयद्यस निगमपरिषन्नेदीयां संविदामयमाश्यम् जननपदवीयातायादश्रमापहरां धियं जनयतु समे देवः श्रीमान् धनञ्जय सारथिः अनुचितपदवीनिश्चिन्तयित्वा प्रयादान्यलमलमतिमात्रत्रासचिन्ताविषादैः उपनिषदमुदाराम् उद्वमन् पाण्डवार्थं शरणमुपगतान्नस्त्रायते शार्ङ्गधन्वा त्रायते शार्ङ्गधन्वा सन्तः सारलिहश्चित्ततमः प्रमथिनीमिमां भजन्तु भगवद्गीता भाष्यतात्पर्यचन्द्रिकाम् गीता भाष्यतात्पर्यचन्द्रिका श्रियःपतन्निखिलजयवर्धने कल्याणैकदानः स्वेतरसमस्तवस्तुविलक्षणानन्दज्ञानानन्दैकस्वरूपः स्वाभाविकानवधिकातिशयज्ञानपदैश्वर्यवीर्यशक्तितेजःसंख्येय स्वाविवदानुरूपैकरूपाचिन्त्या दिव्याद्भुतनित्यनिरपत्यनिरतिशयौज्ज्वल्य सौन्दर्यसौगन्ध्य सौमार्यलावण्ययौवनान्त्यनन्दपूर्णानिधि दिव्यरूपः स्वोचितविविधविचित्रानन्ताश्चर्यनित्यनिरवध्य अपरिमित दिव्यभूषणः स्वानुरूपा संख्येय अचिन्त्य स्वानुरूपा संख्येयाचिन्त्य शक्ति नित्य निरवध्य निरतिशय कल्याण दिव्यायुधः स्वाभिमतानुरूप नित्य निरवध्य स्वरूप रूप गुणविभवैश्वर्यशीलात्यनवधिकातिशया संख्येय कल्याण गुणगण श्रीवल्लभः पूर्ति आयिबिಟ್ಟು स्वसंकल्पान विधायी स्वरूपस्थितिप्रवृत्ति भेदाशेषशेषदैकरूप नित्य निरवध्य निरतिशय ज्ञानक्रियैश्वर्याद्यनन्त गुणगण अपरिमित सूरिभिः अनवरताभिष्टुत चरणयुगलः परमयोग वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः स्वोचित विविध विचित्रानन्त भोग्य भोगोपकरण भोगस्थान समृद्धानन्ताश्चर्यानन्त महाविभवानन्त परिमाण नित्य निरवध्याक्षर परमं व्योमनिलयः विविध विचित्र अनंत भोग्य भोक्तृवर्ग परिपूर्ण निखिल जगदुदय विभवलयलीलः परं ब्रह्म पुरुषोत्तमो नारायणो ब्रह्मादिस्थावरान्तमखिलं जगत् सृष्ट्वा स्वेन रूपेणावस्थितः ब्रह्मादिदेव मनुष्याणां ध्यानाराधनाद्योग
ಧ್ಯಾನಾರಾಧನಾದ್ಯಗೋಚರಃ अपारकारुण्यसौशील्यवात्सल्य उदार्यमहोदधिः स्वमेव रूपं तत्तत् सजातीयसंस्थानं तत्तत् स्वभावं स्वस्वरूपमभाजहदेव कुर्वन् स्वस्वभावम् अजहदेव कुर्वन् तेषु लोकेषु अवतीर्य तैस्तैराराधितस्तत्तरिष्टानुरूपं धर्मार्थकाममोक्षाख्यं फलं प्रयच्छन् अवतरणापदेशेन ಭೂಭಾರ ಅವತರಣ ಅವತಾರಣ ಇಲ್ಲ ಭೂಭಾರಾವತರಣ ಎಸ್ ಎಸ್ अस्मदादीनामपि समाश्रेणीयत्वावतीर्य अस्मदादीनामपि समाश्रेणीयत्वायावतीर्य उर्व्याम् अस्मदादीनामपि अवतीर्य उर्व्याम् अवतीर्य उर्व्यां सकलमनुजनयन निश्चयतां ततः परावर निखिल जन मनोनयन हारि दिव्य चेष्टितानि कुर्वन् पूतना शकट यमलार्जुन अरिष्ट यमलार्जुनारिष्ट प्रलम्बधेनुकालीय कुवलया पीठचाणूरमुष्टिकंसादीन्निहत्य अनवधिक दया सौहार्दान् अनुरागगर्भावलोकान् आलापयिष्यन् आलापामृतैर्विश्वमाप्यायन् निरतिशय सौन्दर्य सौशील्यादि गुणगणाविष्कारेण अक्रूरमालाकारादीन् परमभागवतान् कृत्वा पाण्डुजनयुद्धप्रोत्साहनव्याजेन परमपुरुषार्थलक्षणमोक्षसाधनतया वेदान्तोदितं स्वविषयं ज्ञानकर्मानुगृहीतं भक्तियोगमवतारयामास। तत्र पाण्डवानां कुरूणाञ्च युद्धे प्रारब्धे स भगवान् पुरुषोत्तमः सर्वेश्वरेश्वरः जगदुपकृतिमर्त्यः आश्रितवात्सल्यविवशः पार्थं रथिनम् आत्मानं च सारथिं सर्वलोकसाक्षिकं चकार। एवं ज्ञात्वापि सर्वात्मनान्धो धृतराष्ट्रः सुयोधन विजय कुबुत्सया सञ्जयं पप्रच्छ। சூப்பர். இப்போ அந்த இது வாசிச்சிடும் தாத்பரிய சந்திரிக்கை அந்த இடத்துல ஆயிரத்தோ அது கடைசி பேரா மட்டும் நம்ம வாசிச்சது லாஸ்ட் கிளாஸில் என்ன பார்த்துக்கணும் அது कारणोपासनादिप्रकारेषु अस्त्रभूषणाध्यायादिषु च प्रतिपन्नम्। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्ये वेदान्ताचार्यैरनुगृहीत गीतातात्पर्यचन्द्रिकायाम् अवतारिकाभागे स्वोचितविविधविचित्रेत्यादि विशेषणस्य अवलोकनम्। परं ब्रह्मपुरुषोत्तमो नारायणः इत्यस्य विशेषणरूपेण स्वोचितविविधविचित्रानन्ताश्चर्यनित्यनिरविद्य अपरिमितदिव्यभूषणः
स्वानुरूपासङ्ख्येय चिन्त्य नित्यनिरवद्य निरतिशय कल्याणदिव्यायुधः इति ऐसा पाता चकं ओ एवं स्वरूपतद् एवं स्वरूपतद्गुणौ विग्रहतद्गुणौ च प्रतिपाद्य प्रथमं तद्ग्रन्थभागस्य पारायणमत्र विग्रहाश्रितम् आभरणवर्गम् आयुधवर्गं च दर्शयति स्वोचितेत्यादि पदद्वयेन पूर्वोक्त विलक्षण विग्रह विशिष्टं स्वरूपसिद्धस्वशब्दार्थः अत्र आयताश्च सुवृत्ताश्च बाहवः परिघोपमाः सर्वभूषणभूषार्हाः किमर्थं न विभूषिताः इत्यादि भाव्यम् किरीटहारादिरूपेण वैविध्यम् एकजातीयेष्वपि मणिकाञ्चनादिद्रव्यविशेषणविशेषवर्णसंस्थानादिविशेषविशिष्टव्यक्तिभेदाद् वैचित्र्यम् अपरिमितेत्यसङ्ख्येयत्वोक्तेः अनन्तत्वमाश्च आश्रय इति स्यात् छ इति अनन्तत्वम् आश्रयविशेषणम् अनवधिकाश्चर्य रसावहत्वम् अनन्ताश्चर्यत्वम् अथवा अनन्तानि आश्चर्याणि संस्थानविशेषसुगन्धसुखस्पर्शत्वादीनि येषां भूषणानान्तानि तथा इत्युक्तानि तथोक्तानि नित्यनिरवध्यशब्दौ पूर्ववत् अपरिमितत्वम् असङ्ख्येयत्वमेव न तु ह्रस्वदीर्घादिपरिमाणविरहः यद्वा अनन्तेत्यसङ्ख्येयत्वम् अपरिमितेति च विग्रहानुरूपमहत्त्वं विवक्षितम् भूषणायुधयोः दिव्यत्वम् अप्राकृतत्वम् पूर्वोक्त गुणगण विग्रह आभरण विशिष्ट स्वरूपं स्वानुरूपेत्यर्थः असंख्येयेति पंचायुधत्व प्रसिद्धिः प्राधान्यादिति भावः अचिन्त्यशक्तिति कुठारटङ्ककुद्दालादिभिः प्रत्येकं कृच्छसाध्यं सालशौल वसुधातल विदारणं एकेन हि महेशुना कृतमिति भावः सालशैल वसुधातल विदारणं एकेन हि महेशुना कृतमिति भावः निरतिशय कल्याणत्वं निरतिशयानन्दत्व आनन्दावहत्वं भूषणकोटावपि अनुप्रवेशात् यद्वा लोके यान्यायुधलक्षणानि मङ्गलावहतया प्रसिद्धानि तैः सर्वैः सम्पूर्णत्वम् स्वोचितविविधविचित्र अनन्ताश्चर्यनित्यनिरवध्य अपरिमितदिव्यभूषणः स्वानुरूपासङ्ख्येय अचिन्त्य नित्यनिरवध्य निरतिशयकल्याणदिव्यायुधः इति विशेषणद्वयोः निरूपणं कृत्वा अस्मत्कृते परिचाययति एवं स्वरूपतद्गुणौ विग्रहतद्गुणौ च प्रतिपाद्य परमपुरुषस्य स्वरूपानुरूपगुणः स्वरूपम् एवञ्च तद्गुणः परमपुरुषस्य दिव्यमङ्गलविग्रहः तद्गुणः इति एतदुभयं विशेषणचतुष्टयेन पुरुषोत्तमस्य तस्य श्रीमन्नारायणस्य प्रतिपादितम्
ज्ञानानन्दैकस्वरूपः इति स्वरूपगुणः एवं ज्ञानानन्दैकस्वरूपः इत्येवं रूपेण स्वरूपगुणः एवं स्वाभाविकानवन्तिका इत्यादि वीर्यशक्तितेजस्सौशील्ये इत्यादि तस्य परमपुरुषस्य विग्रहगुणः दिव्यमङ्गलविग्रहगुणः विग्रहः अस्ति इत्यपि अभूत् विग्रहे दिव्यमङ्गले गुणानां शेवधित्वमपि अस्ति इत्येवं रूपेण उपपादितं भवति। अनेन परैः उच्यमान विग्रहयोगः विग्रहगतगुणयोगः यो निषिध्यते सः सर्वथा तिरस्कृतो भवति। पारमार्थिकरूपेण तस्य परमपुरुषस्य कृते विग्रहो नास्ति, विभूतिर्नास्ति, ऐश्वर्यन्नास्ति, सः निर्गुणः इत्यादिरूपेण प्रतिपाद्यमानः अंशः सर्वथा तिरस्कृतो भवति इति विज्ञापितं भवति इत्यस्मत्कृते वेङ्कटनाथवर्याः परिचाययन्तः अग्रिमविशेषणस्य स्वरूपम् उपपादयन्ति। विग्रहे आभरणानि भवन्ति, विग्रहे आयुधवर्गोऽपि भवति। आभरणानि किरीट कुण्डल वनमालादि रूपेण परमपुरुषस्य दिव्यमङ्गलविग्रहे आभूषणानां सत्त्वम् उपपाद्यते। तदपि आभूषणानि केवलम् अपारमार्थिकानि इति तु न, पारमार्थिकरूपेणैव परमपुरुषः किरीटादिदिव्यभूषणः, पारमार्थिकरूपेणैव परमपुरुषः आयुधादिभिः विशिष्टः शङ्खचक्रगदाधरः इत्येवं रूपेण विश्वरूपनारायणस्य स्वरूपोपपादनवेलायाम् अनन्त आयुधानामपि सत्त्वम् उपपाद्यते। अनन्त आयुधविशिष्टस्य तस्य केवलं शङ्खचक्रगदाशार्ङ्गम् इत्येवं रूपेण उपपादनं कथं युज्यते, अथवा षडायुधोपेतत्वेन रूपेण तस्य स्वरूपोपपादनं कथं युज्यते इत्येवं रूपेण शङ्कायां सत्यामपि अत्र समाधानं दर्शयन्ति। तेषां केवलं प्राधान्यानुपपादनं, तत्कृते तु अनन्तानि आयुधानि भवन्ति। अतः परमपुरुषः पारमार्थिकरूपेणैव विग्रहविशिष्टः सः, दिव्यमङ्गलविग्रहविशिष्टः सः, दिव्यैः आयुधैः उपेतः, दिव्यैः आभूषणैः अपि सर्वैः विभूषितः इति अत्र दर्शयन्ति। यत् विग्रह आश्रित आभरणवर्गम् आयुधवर्गञ्च दर्शयति स्व उचित इत्यादि पदद्वयेन। स्व उचित इत्युक्तं खलु, स्वस्य कृते यत् उचितम् आभरणं तत्, स्वस्य परमपुरुषस्य कृते यत् उचितं यत् आभूषणादिकं तत्, आयुधः अपि उचितः एवञ्च आभूषणमपि उचितम्, अनुचितं न भवति इत्यर्थः। नाम उचितरूपेणैव वज्रवैडूर्यादिविशिष्टकाञ्चनमय दिव्य आभूषणानि, तानि आभूषणानि कस्य इति चेत् पूर्वोक्तविशेषणद्वययुक्तस्य, यः पूर्वं विग्रहविशिष्टत्वेन रूपेण गुणविशिष्टत्वेन रूपेण उपपादितः तस्य इत्यर्थः। अतः पूर्वोक्तविशेषणद्वयविशिष्टः एव परमपुरुषः स्वशब्दस्य अर्थः। नाम स्वस्य इति चेत् विग्रहगुणोपेतस्य परमपुरुषस्य इत्यभिप्रायः। अतः तद्दर्शयन्ति
पूर्वोक्त विलक्षण विग्रह विशिष्टं स्वरूपम यहाँ पूर्व विशेषणेषु विग्रह विशिष्टत्वेन रूपेण उपपादितः तदपि विलक्षण विग्रह विशिष्टत्वेन रूपेण वैलक्षण्यं कीदृशं ये चेतनानां यत् विग्रहादिकं भवति एवमेव अचेतनानां यत् विग्रहादिकं भवति तदपेक्षया सर्वथा विलक्षण विग्रह विशिष्टत्वं परमपुरुषस्य तादृशः एव परमपुरुषः अत्र स्वशब्देन उच्यते नाम विग्रहगुणविशिष्टस्य परमपुरुषस्य आयुधवर्गः प्रतिपाद्यते विग्रहगुणविशिष्टस्य परमपुरुषस्य आभूषणवर्गः च प्रतिपाद्यते इत्यभिप्रायः। अत्र कथम् इति चेत् श्रीमद्रामायणे आयताश्च सुवृत्ताश्च बाहवः परिघोपमाः इति श्रीरामचन्द्रस्य सीतारामचन्द्रस्य परमपुरुषविभवावतारभूतस्य तस्य स्वरूपोपवर्णनवेलायां भवतां दिव्यमङ्गलविग्रहं लावण्यभूयिष्टं सौन्दर्यभूयिष्टं बाहवः अपि परिघोपमाः इत्येवं रूपेण उपपादयति। यथा गजस्य शुण्डः भवति तत्सदृशः एवं गजस्य तुण्डे यादृशबलवैशिष्टं सौन्दर्यं फ्लेक्सिबिलिटी नाम स्वाभाविकरूपेणैव तत् शुण्डादिकं चित्रविचित्ररूपेण यथा कथमपि तत् स्वां परिवर्तयितुं शक्यं तथा भवदीय तत्र बाहुविशेषः तत्तादृशसौन्दर्यविशिष्टं तत् एवं रूपेण अत्यन्तसुन्दरलावण्यादिभूयिष्ट बाह्वोः मध्ये किमपि आभूषणं न दृश्यते खलु। किमर्थं ते आभूतानि आभूषणानि न विभूषितानि इति परमपुरुषं परमात्मानं श्रीरामचन्द्रं ऋषयः पृच्छन्ति। दर्शनं कृत्वा तं पृच्छन्तीव यथा भाति तथा। वयमपि कदाचित् मन्दिरादिषु श्रीदेवाधिराजस्य श्रीमन्नारायणस्य सम्पत्कुमारस्य अभिषेकसन्दर्भेषु अभिषेकपीठे विराजमानस्य तस्य दर्शनं कृत्वा तदानीम् आभूषणादिरहितः केवलं वस्त्रयुग्मं धृत्वा अभिषेकार्थं श्रीभूमिभ्यां सहितः तत्र अभिषेकपीठे विराजमानो भवति। तदानीं वयमपि भावयामः किमर्थम् आभूषणानि न विभूषितानि इति। तदानीं वयमेव तस्य समाधानं प्राप्नुमः। अभिषेकपीठे इदानीं स्नानार्थं विराजमानः अतः आभूषणादिरहितः एव विराजते इत्येवं रूपेण तत्तादृशभावः अपि अस्मत्कृते मा भवेदिति कृत्वैव तत्र लक्ष्मीवेङ्कटेश्वरस्वरूपेण विराजमानः तिरुपतौ विराजमानः सः परमपुरुषः दिव्यमङ्गलविग्रहविशिष्टवेषेण अभिषेकपीठेऽपि कवचैः आयुधादिभिः दिव्यमङ्गलविग्रहे आभूषणादिभिः अपि रहितः सहितः एव अभिषेकादिकं सः स्वीकरोति। एवमपि वयं दर्शनं बहुत्र कुर्मः खलु। अतः आयताश्च सुवृत्ताश्च बाहवः परिघोपमाः परन्तु सर्वभूषणभूषारः जगतीतले यानि यानि आभूषणानि वर्तन्ते तेषां सर्वेषाम् आभूषणानां कृते
ಅಯಂ ದಿವ್ಯಮಂಗಲ ವಿಗ್ರಹ ಯೋಗ್ಯ ಅತಃ ದರ್ಶನಾರ್ಥಂ ನಾಮ ಧಾರಣಾರ್ಥಂ ಸಮಸ್ತ ಯೋಗ್ಯತಾ ವಿಶಿಷ್ಟೇ ಏತಸ್ಮಿನ್ ದಿವ್ಯಮಂಗಲ ವಿಗ್ರಹೇ ಕಿಮರ್ಥಂ ಆಭೂಷಣಾನಿ ನ ಧೃತಾನಿ ಇತ್ಯೇವಂ ರೂಪೇಣ ಪೃಚ್ಛತಿ ಭಗವಂತಂ ತದಾನೀಂ किमर्थं न विभूषित इत्यादि यत् उपपादितं तत्र तत्तादृशं स्वरूपम् अत्र प्रतिपाद्यते इति च दर्शयन्ति इत्यभिप्रायः। अत्र किरीटहारादिरूपेण वैविध्यं किरीटहारादि तत्र किरीट केयूर इत्यादि रूपेण उपपादनमस्ति खलु तत्किमत्र विशेषणरूपेण उपपाद्यते तत्र आभूषणेषु विविधतां दर्शयितुम् अत्र किरीटं हार केयूर कटक इत्यादि रूपेण विविध आभूषणानाम् उपपादनं क्रियते खलु अतः तदत्र उपपादयति इत्यभिप्रायः। किरीटहारादिरूपेण वैविध्यं तत्र उपपादितं विविधता नाम विविध आभूषणानि विविध आयुधानि इत्यर्थः। एवम् एकजातीयेष्वपि मणिकाञ्चनादिद्रव्यविशेषवर्णसंस्थानादिविशेषविशिष्टव्यक्तिभेदात् अत्र विचित्रतापि अस्ति। एकमेव आभूषणादिकं शङ्खचक्रादिकं परन्तु तत्र वर्णव्यत्ययः भवति आकारविशेषः भिन्नरूपेण भवति। कदाचित् माणिक्यभूयिष्टं तद् शङ्खद चक्रधारणं करोति कदाचित् यदा वज्रभूयिष्टं शङ्खचक्रधारणं करोति। एवं रूपेण तत्र विचित्रतापि भवति विविधतापि वर्तते विचित्रतापि वर्तते। एक एव आयुधः अद्य माणिक्यभूयिष्टः भवति श्वः रत्नभूयिष्टः भवति परश्वः केवलं स्वर्णाङ्कितः भवति। एवं विचित्ररूपेणापि भवति इत्यर्थः। एकपार्श्वेन पश्यामः चेत् रत्नायुधरूपेण दृश्यते अपरपार्श्वेण पश्यामः चेत् काञ्चनायुधरूपेण दृश्यते अन्यस्मात् वयम् आलोकयामः चेत् कदाचित् तत् रजतायुधरूपेण दर्शनं यच्छति। एवं रूपेण विविधतापि अस्ति विचित्रतापि वर्तते। अतः तद्वैचित्र्यं कीदृशमिति चेत् वर्णसंस्थान आधारेण अथवा द्रव्यविशेषादि अंकितत्व आधारेण इत्यर्थः। द्रव्यविशेष वर्णसंस्थानादि विशेषविशिष्ट व्यक्तिभेदात् तत्र आयुधानां व्यक्तिषु भेदस्य दर्शनात् तत्र वैचित्र्यं तत्र दर्शितम् इत्यर्थः। एवं अपरिमित असंख्येयत्वम् अपरिमितत्वं नाम आयुधानां संख्यायामपि परिमितिः नास्ति आभूषणानां संख्यायामपि इयत्ता परिमितिः नास्ति इयन्ति एव आयुधानि इयन्ति एव आभरणानि इति न। कदाचित् वयं दिव्यदेशेष्वपि पश्यामः खलु तिरुवल्लिक्केणि मध्ये तत्र पार्थसारथेः मन्दिरे श्रीरङ्गक्षेत्रे श्रीरङ्गनायकस्य सन्निधौ तत्रापि काञ्चीपुरक्षेत्रे देवाधिराजस्य सन्निधौ तत्र आभूषणानाम् आधिक्यं भवति परिमितिः न भवति। अस्मिन् दिने मौक्तिकाहारस्य दर्शनं हारस्य धारणं करोति अपरस्मिन् दिने वज्रखचितस्य आभरणस्य मालाविशेषस्य धारणं करोति। एवं रूपेण तत्र परिमितिः नास्ति। ईदृशमेव आभूषणे भूषणत्वम् ईदृशमेव आभूषणे अथवा आयुधादिषु धारणत्वम् इत्येवं रूपेण नास्ति। अतः अपरिमितत्वम् असंख्येयत्वं
तत्केन ज्ञायते अनन्तत्वञ्च अनन्तत्वम् आश्रयविशेषणार्थम् अनन्तरूपेण विद्यते अधिकाधिकानाम् अपि सः आश्रयः भवितुमर्हति केवलम् एकस्यैव आयुधस्य एकस्यैव दिव्यभूषणस्य इयतामेव आभूषणानाम् इयतामेव आयुधानाम् आश्रयत्वं तस्य इति तु न नियमः सर्वाण्यपि आयुधानि सर्वाण्यपि आभूषणानि सः परमपुरुषः धारयितुं शक्तः धृत्वा च अस्मत्कृते चित्रविचित्ररूपेणापि दर्शनम् अनुगृह्णाति इत्यर्थः अनवधिकाश्चर्या रसावहत्वम् अनन्ताश्चर्यत्वम् आश्चर्यमपि अनन्तरूपेण भवति तत्रापि अवधिः नास्ति अस्मिन् दिने एकरीत्या आश्चर्यं परस्तात् दिने अन्यरीत्या आश्चर्यम् एकस्मिन् दिने एव प्रातः एकरीत्या आश्चर्यावहत्वं सायं समये आश्चर्यावहत्वं दिव्यदेशादिष्वेव वयं तत्तादृश आश्चर्यावहत्वं दिव्यमङ्गलविग्रहे दिव्यमङ्गलमन्दिरादिषु वयम् आलोकयितुं शक्नुमः इति चेत् तत्र परमपुरुषस्य आश्चर्यावहत्वम् इयत्ता परिमितमिति तु वक्तुमेव न शक्नुमः अतः अनवधिक आश्चर्यरसावहत्वम् अत्र भिन्नभिन्नानां रसानामपि अनुभवः भवितुमर्हति तत्तादृश अनुभवो भवितुमर्हति इति तु पूर्वाचार्याः एव सर्वेपि स्वीय पञ्चस्तवादिस्तोत्रादिषु अस्मत्कृते अनुभूय अनुग्रहमपि अकुर्वन् इति तु जानीमः एव अथवा अनन्तानि आश्चर्याणि संस्थानविशेष सौगन्ध्यसुखस्पर्शत्वादीनि येषां भूषणानि कदापि भारवहरूपाणि न भवन्ति वयमेव स्वर्णमालादिकं कदाचित् अधिकाधिकभारविशिष्टं भवति चेदपि अत्यन्तम् आनन्देन धारयामः अस्मत्कृते कदाचित् तत् भारवहं भवेत् अतः विसृज्यापि स्थापयामः परमपुरुषस्य कृते कदापि तत् भारवहमेव न भवति वयम् अस्मत्कृते भारवहं भवति खलु इति विचिन्त्य तत्कृते भारवहं भवेदित्येवं रूपेण विसर्जयामः परन्तु तत्कृते तु तद्भारवहमेव नास्ति किमर्थमिति चेत् अण्डकोटिब्रह्माण्डस्य भारमेव सः वहते इति चेत् एतादृशस्य केवलस्य एकस्य आभूषणस्य भारवहत्वं कथं स्यात् अत एव अपरिमितकवचादीनामपि स्वर्णकवचं रत्नकवचम् इत्यादिकं परमपुरुषः धारयति तदपि 5 वा 6 कदाचित् 10 कदाचित् 20 किलो परिमितमपि भवति कियत् एतावत् भारवः आभूषणानां धारणं वैरमुडिप्रभृतीनां राजमुडिप्रभृतीनाम् इतोपि अनंत भारविशिष्ट किरीटादीनां धारणादि अवसरे अस्मत्कृते मनसि विचिन्तनं भवति एतत् अधिकाधिकभारवहं परमपुरुषस्य कृते क्लेशाय कल्पेत इति परन्तु वयम् आस्माकीन भारवहत्वं यत् क्लेशाय भवति तत्तादृशं मनसि विचिन्त्य भावयामः परन्तु परमपुरुषस्य कृते तत् भारवहमपि न भवति अतः आश्चर्याणाम् अनन्तानां विचित्राणां च आभूषणानाम् आयुधानां च येषः परमपुरुषः धारणं करोति तत् परमपुरुषस्य कृते अत्यन्तसुखावहम्
भक्तः परमप्रीत्या यत्किमपि धारयति तत्सर्वमपि सः अत्यंत सुखस्पर्शावहत्वेन रूपेण धारयितुं समर्थः, धर्तुं समर्थः। अस्मान्नेव सः परमपुरुषः धरते, धारणं करोति इति चेत् एतेषाम् आभूषणानां किमुत, एतेषाम् आयुधानां किमुत। कदाचित् चिन्तयामः अपि सर्वदा आयुधधारी एषः अनन्त आयुधानां धारणं कृत्वा तिष्ठति, किम् एतस्य कृते क्लेशो न भवति वा इति। सर्वथा क्लेशावहो नास्ति। अतः आश्चर्याणाम् एतेषां सुखस्पर्शत्वेन रूपेणैव धारणं करोति। एवं रूपेण विराजमानः सः परमपुरुषः सर्वथा सर्वदा इत्युक्तत्वात् केवलम् एतदवस्थगुणावस्थायामेव धारणं करोति, निर्गुणावस्थायाम् एवं रूपेण न इति अवस्थाद्वयवैशिष्ट्यकल्पनं यत् परैः क्रियते तत्सर्वथा अस्मत्कृते स्वीकारार्हं न इति दृष्ट्या एतत् अस्मत्कृते परिचाययति। अतः अग्रिमं तत् विशेषणद्वयम् एतद्